धर्मक्षेत्रे कुरुक्षेत्रे समयेतारुसव मम पापनवासेव किन्मपूर्मद संजय कापन्यतो सोमररे स्वभाव पृच्छामि सम्रन्द सम्पूर्णचेता हे चेदसामिच्चितं रुदितं मे शिक्षस्यं सार मापाप्रपन्नम् अचोचानन्दचोजस्वं विग्रहवाणं सपाशसे कटासूना कटासूजा ज्ञानशोचन्निपण्डितः नत्वेवाहं जातु नासं नत्वं वेने च नापिपा न चेवानापविश्यामः सर्वे भयपतः परं तेहि नित्यम् अवतोऽयं तेहे सर्वस्य भारत तस्मात् मूढानि न त्वं शोचितुमर्हसि हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्याति संयाति नवानि ते नैनं जिन्दस्थिरस्तामि नैनं पहति पावतः न चैवं क्लेदयन्तापो न चोदयति मारुतः जातश्चरितो मृत्यो रुमं जन्मस्य रुद्धस्य च तस्मानि मूढानि न त्वं शोचितुमर्हसि हरे कृष्ण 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 हरे